ओम नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकि रामायणम् अयोध्याकाण्डम् चतुरधिकशततमः सर्गः। रामभरत संवादः। तं तु राम समाज्ञाय भ्रातरं गुरुवत्सलं लक्ष्मणेन सह भ्रात्रा प्रष्टुं समुपचक्रमे। किमेतदिच्छेयमहं श्रोतुं प्रव्याहृतं त्वया यस्मात् त्वमागतो देशम् इमं क्षीरजटाजिनीं यन्निमित्तमिमं देशं कृष्णाजिनजटाधरः हित्वा राज्यं प्रविष्टस्त्वं तत्सर्वं वक्तुमर्हसि। इत्युक्तः कैकेयी पुत्रः काकुस्तेन महात्मना प्रगृह्य फलवत्पूयः प्राञ्जलिर्वाक्यमब्रवीत्। आर्यं तात परित्यज्य कृत्वा कर्म सुदुष्करं गतस्वर्गं महाबाहो पुत्रशोकाभिपीडितः। स्त्रिया नियुक्तकैकेय्या मम मात्रा परन्तप चकार सुमहत्पापम् इदमात्मयशोकरम्। सा राज्यफलमप्राप्य विधवा शोककर्षिता पतिष्यति महाघोरे निरये जननी मम। तस्य मे दासभूतस्य प्रसादं कर्तुमर्हसि। अभिषिञ्चस्व चाद्यैव राज्येन मघवानिव। इमा प्रकृतयः सर्वाः विधवा मातरच्छयाः त्वत्सकाशमनुप्राप्ताः प्रसादं कर्तुमर्हसि। तदानुपूर्व्या युक्तं चात्मनि मानद राज्यं प्राप्नुहि धर्मेण सकामान् सुहृदः कुरु। भवद्भविधवा भूमिः समग्रा पतिना त्वया शशिना विमलेनेव शारदी रजनीयता। येभिश्च सचिवैः सार्धं शिरसा याचितो मया भ्रातुशिष्यस्य दासस्य प्रसादं कर्तुमर्हसि। तदिदं शाश्वतं पित्र्यं सर्वं प्रकृतिमण्डलं पूजितं पुरुषव्याघ्रं नातिक्रमितुमर्हसि। एवमुक्त्वा महाबाहुः सबाष्प कैकेयीसुतः रामस्य शिरसा पादं जग्राह विधिवत् पुनः। तं मत्तमिव मादङ्गं निःश्वसन्तं पुनः पुनः भ्रातरं भरतं रामः परिष्वज्येदमब्रवीत्। कुलीन सत्त्वसम्पन्नः तेजस्वी चरितव्रतः राज्यहेतो कथं पापम् आचरेन्मद्विदो जनः। न दोषं त्वयि पश्यामि सूक्ष्मम् अप्यरिसूदन। न चापि जननीं बाल्यां त्वं विगर्हितुमर्हसि। कामकारो महाप्राज्ञ गुरूणां सर्वदा नग उपपन्नेषु दारेषु पुत्रेषु च विधीयते। भयमस्य यथा लोके संख्याता सौम्य साधुभिः भार्या पुत्रा च शिष्या च त्वमपि ज्ञातुमर्हसि। वने वा चीरवसनं सौम्य कृष्णाजिनाम्बरं राज्ये वापि महाराजः मां वासयितुमीश्वरः। यावत् पितरि धर्मज्ञे गौरवं लोकसत्कृते तावत् धर्मभृतां श्रेष्ठ जनन्यामपि गौरवम्। एताभ्यां धर्मशीलाभ्यां वनं गच्छेदि राघव। मातापितृभ्यामुक्तोऽहं कथमन्यत् समाचरे। त्वया राज्यम् अयोध्यायां प्राप्तव्यं लोकसत्कृतं वस्तव्यं दण्डकारण्ये मया वल्कलवाससाम्। एवं कृत्वा महाराजः विभागं लोकसन्निधं व्यादिश्य च महातेजाः दिवं दशरथो गतः। स च प्रमाणं धर्मात्मा राजा लोकगुरुस्तव पित्रा दत्तं यथा भागम् उपभोक्तुं त्वमर्हसि। 14 समासौम्य दण्डकारण्यमाश्रितः उपभोक्ष्ये त्वहं दत्तं भागं पित्रा महात्मना। यदब्रवीन्मां नरलोकसत्कृतः पिता महात्मा विबुधादिपोपमः
तदेव मन्ये परमात्मनो हितं न सर्वलोकेश्वर भावमप्यहम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अयोध्याकाण्डे रामभरतसंवादो नाम चतुरधिकशततमः सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।